प्रभातम प्रिय साथियों, स्वागत है आप सबों का सरल संस्कृत संभाषण इस यूट्यूब चैनल पे। आइए हम लोग आज का ताजा समाचार संस्कृत में सुनते हैं। अभिवादये अहम अस्मि अमित कुमार झा। स्वागतमस्ति भवतां भवतीनां च एतस्मिन् वार्ता संस्करणे। सम्प्रति वार्ताः श्रूयन्ताम्। मोदी वर्यः पुरुषायुषं जीवतु। भारतस्य प्रधानमन्त्री नरेंद्र मोदी वर्यः 77 वर्षीयो सः पुरुषायुषं जीवत्। भारत हिताय समर्पित जीवितः स्वशिशाद ईशितं साधयतु इति आशास्। अद्वितीया संस्कृत दिनपत्रिका सुधर्म। मोदीवर्यस्य स्वकीयं शिशाद ईशितं किमपि नास्ति। तदस्ति भारतस्य शिशाद ईशितं। तस्य पूर्वजाः राजकीयम् अधिकारम् अनास्वाद्य सरलं जीवितं यापितवन्तः। तत्कुटुंब सदस्यापि राजकीयाधिकारात् दूरं स्थिता। एतत् अस्ति मोदी वर्यस्य वैशिष्ट्यम्। भारतस्य प्रधानमन्त्रिषु मोदी वर्यो विशिष्यते राष्ट्रपति वर्या द्रौपदी मुर्मू महोदया। श्री नरेंद्र मोदी वर्यः भारत गौरवम् अवर्धयत् इति प्रोच्य तम् अभ्यनन्दत्। मोदीवर्य प्रधानमंत्री न अभविष्यत् चेत् तर्हि किं किं न अभविष्यत् इति मनश्चिन्तयति। इयन्ति वर्षाणि अधिकार सुखम् आस्वादितवता कांग्रेस पक्षिण भारत हिताय यत् न अकारी तद् अकारी दृढ़ संकल्पेन मोदी वर्येण तस्य संकल्पे भारतीय जनता पक्षः राष्ट्रीय स्वयंसेवक संघः अन्याश्च संघटनाः सहायाः संवृत्ताः। विकसित भारतं निर्मितो मोदी वर्यः स्वसंकल्पात् कर्हिचिन् न विरमतु। भारत गौरवम् अग्रेपि वर्धयतु। भारत आत्मानम् अभिजानात्। प्रिय श्रोतारः, अग्रिम वार्तां वयं पुनः शृणुमः। जम्मू काश्मीरे निर्वाचनं श्रीनगर केन्द्र प्रशासिते जम्मू काश्मीर प्रदेश विधानसभायाः निर्वाचने प्रचलत् अस्ति। मध्याह्ने 3:00 50.50% अभवत् इति निर्वाचन आयोगस्य अधिकारिणो असूचयत्। दृढ़ भद्रता मध्ये 16 विधानसभा क्षेत्रेषु प्रातः 7:00 निर्वाचनम् आरब्धम्। किश्तवाड़ मध्ये गरिष्ठ प्रमाणे 70% कनिष्ठ प्रमाणे पुलवामायां 37, पोरा मध्ये 43, दूरु मध्ये 41, कोर्कनगर मध्ये 41 पर्यन्तं मतदानम् अभवत्। बहवः जनाः मतदानाय बहिः आगत्य मतदाने भागीभूताः इति एव सन्तोषस्य विषयः इति पीडीपी शासकाभ्यर्थी अवदत्। प्रिय मित्राणि, पुनः वयं नूतन वार्तां शृणुमः। प्रधानी भावुकः। भुवनेश्वरं पूर्वं मम सर्वेषु जन्मदिनेषु मातृसमीपं गत्वा प्रणम्य आशीषो प्राप्नोमि स्म। तदा माता गुडखण्डं खादयति स्म। परमिदानीं सोऽवसरो नास्ति इति प्रधानी नरेन्द्र मोदी स्वबाल्यादिनानि अस्मरत्। अहं यत्र कुत्रापि वार्ते चेदपि जन्मदिने मातृसमीपं गच्छामि स्म। इदानीं मन्माता दिवङ्गता इति भावुक सञ्जातः। मोदेः 74 जन्मदिने राष्ट्रपतिः द्रौपदी मुर्मुवर्या, उपराष्ट्रपतिः जगदीप धनकरः, प्रतिपक्षनायकः राहुल गान्धी, सांसदाः, नायकाः, मुख्यमन्त्रिणः, राज्यपालादयः प्रधानिने जन्मदिनस्य शुभाशयान् असूचयन्। प्रियमित्राणि, पुनः वयं मुख्यवार्तां शृणुमः। विश्वकर्मा जयंती समाचरिता। मैसूरु उत्तम संस्कारं संस्कृतिं च समाजाय प्रदत्तवान् महापुरुषः विश्वकर्मा इति शासकः के हरीश गौडो भाषत। मंडल प्रशासन कन्नड़ संस्कृति विभागस्य नगरस्य कालमन्दिरे विश्वकर्मा जयंती कार्यक्रमस्य आयोजनम् अकुरुताम्।
प्रत्येकं मानवः अद्य यत्किमपि कार्यं कृत्वा जीवननिर्वहणं करोति नाम विश्वकर्मणा प्रदत्ता एव वस्तुः। अस्मिन् युगे यत्किमपि विवाह शुभकार्यं कृषिकार्यं देवालये मूर्तिं प्रतिष्ठाप्य पूजाकार्या चेदपि विश्वकर्मणः सहकारः महत्त्वं विश्वकर्मणं सहकारः महत्वपूर्णमिति शासको वदत्। शासक श्री एस श्रीवत्सः रघुकौटिल्यः तुमकुरु विश्वकर्म पीठस्य श्री नीलकंठाचार्य स्वामिनो आसन्। संदर्भेष्विन अयोध्या बालराम विग्रह से कर्ता अरुण योगीराजः चिंतका प्रोफेसर सी नगण पद्मश्री क्रीडालु डॉक्टर के एस राजणश्च पुरस्कृताः। प्रिय मित्राणि अग्रिम वार्तां पुनः वयं बुकर प्रशस्ते षड्जनाः लंडन आंग्ल भाषायां निर्मीयमानायां साहित्यकृतये दीयमानायै बुकर प्रशस्तये अंतिम चयनाय षड् लेखकाः वर्तन्ते। इदं प्रथमतया पट्टिकायां पञ्च महिलाः वर्तन्ते। बुकर प्रशस्ति विजेतॄणामध्येयं नवेम्बर 12 दिनाङ्के प्रकटयिष्यते। पेर्शिवल समन्ता हार्वे एल्वयान दुडेन सार्लेट वुड राचेल कुशनर अन्ये च लेखकाः। मित्राणि अग्रिम वार्तां वयं पुनः ध्यानेन शृणुमः। गणेश पूजया कांग्रेस क्रुद्धः भुवनेश्वर मौरिषा सर्वोच्च न्यायालयस्य मुख्य न्यायमूर्तेः डी वाई चन्द्रचूडवर्यस्य गृहे गणेशोत्सव पूजायां प्रधानी भागी अभवत्। एतद्विषये प्रतिपक्षाणां न्यायतज्ज्ञानां टीकाभिः सञ्जात विवादे प्रधानी मोदी प्रतिक्रियां प्रादात्। अहं गणेश पूजायां भागं स्वीकरोमि इति कांग्रेस पक्षः तत्पूर्वकर्तारो क्रुद्धाः। समाजभंगाय यतमाना अधिकारस्थान प्रेप्सो एते इदानीं पर्वणो विषयेपि समस्यां सृजन्ति। अपि च अस्मिन् सन्दर्भे एव कर्णाटक राज्ये गणेश विग्रहस्य बन्धनं कांग्रेस सर्वकारेण अकार्यम्। महिलाभ्यः वार्षिकं 10,000 रूप्यकप्रदानस्य ओडिशा भारतीय जनता पक्ष सर्वकारस्य अयोजनां सुभद्रां प्रधानी लोकाय पर्यचाययत्। श्रोतारः पुनः वयं वार्ताः। एयर मार्शल अर्जन सिंह भारतीय वायुदलस्य आद्यः महावायु आयुक्तः समभवत्। नवषष्ट्यधिक-1990 वर्षे निवृत्तेः अनन्तरं वायुदलस्य सुधारणायै कल्याणायै च कार्यकरणम् अन्ववर्तत। 61-अधिक-90 वर्षपर्यन्तम् एषः विविधदेशेषु भारतस्य राजदूतः भारतीय हाईकमिशनर भूत्वा सेवाम् आर्पयत्। एकवर्षकालं देहल्याः लेफ्टिनेंट गवर्नर स्थानं निरवहत्। प्रियमित्राणि एतस्य उपायनानि स्मृत्वा भारत सर्वकारः 2002 वर्षे अर्थात 2002 वर्षस्य जनवरी मासे एतस्मै वायुदलस्य मार्शल इति स्थानं प्रादात्। अपि च वायुदलस्य आद्यं 5 अधिकारिणम् अकरोत्। एतस्य उपायनानां स्मरणार्थं पनागर वायुनिस्थानम् अर्जन सिंह वायुनिस्थानम् इति पुनर्नामकरणं कृतम्। 17-2000 वर्षस्य सेप्टेम्बर 16 दिनाङ्के स्वस्य 97तमे वयसि निधनम् अगात्। प्रिय श्रोतारः अन्तिमे मुख्य वार्ता सांख्यशास्त्र अध्ययनं विद्वान् डॉक्टर एच.वी. नागराजराव मैसूरो संख्याः लोके सर्वेषां प्राणिनां दुःखत्रयं वर्तते इति अभिप्रयन्ति यत् आहो दुःखत्रयाभिघाता जिज्ञासा तदा घातके हेतौ दुष्टे शापार्थात् चिन्नैकान्तात् अत्यन्ततो भावात्। तो दुःखत्राभिघाता जिज्ञासा तदाघातके हेतो दुष्टे शापार्था चेन्नेकान्तात्यन्ततो भाव। दुःखत्रयमिति आध्यात्मिकम् आधिभौतिकम् आधिदैविकम् च। आध्यात्मिकम् आत्मनि एव जायमानं रोगादिकरणम् एव दुःखम्। को वा रोगैर न पीडित इति उक्ति अनुसारेण रोगाः सर्वान् नरान् पीडयन्ति।
राजा वा रंको वा पंडितो वा मूर्खो वा रूपवान वा कुरूपो वा सर्वोपि व्याधिभिः आदिभिश्च पीड्यत इव। आदि भौतिकं दुःखं च परैः शत्रुभिः हिंस्र प्राणिभिः व्याघ्रादिभिः कीटैर्मशकादिभिः अन्यैर्वा सृज्यमाना बाधा अस्मिन् प्रपञ्चे न कोऽपि अपि एतैः दुःखैः विमुक्तो दृश्यते। आधिदैविकं दुःखं च भूकंप अतिवृष्टि अनावृष्ट्यादिभिः जायमानं दुःखं न कोऽपि नरः तन्निवारयितुं शक्नोति। अतो मानवस्य मनीषावतः एतद् दुःखत्रय निवारण हेतौ जिज्ञासा जायते। सर्वो हि प्राणी दुःखं मे मा भूत् इति आशा अस्ति। तत्र प्रत्यक्षा दुःख निवारण हेतवः सन्ति सत्यम्। औषधानि रोगान् निवारयन्ति, आयुधानि शत्रून् दूरे क्षिपन्ति, दृढ़ गृहाणि धनराशिश्च आदि दैविक दुःखं परिहरन्ति इति दृष्टम्। तथापि तत्रैकान्तत्वं नास्ति। औषधेषु सत्स्वपि कदाचित् रोगाः नैव अपगच्छन्ति। वैद्यैः उपचर्यमाणा अपि राजादयः ज्वरशिरोवेदनादिभिः पीड्यमाना दृश्यन्ते। स्वसैन्यापि बहवः शत्रुभिर्हताः श्रूयन्ते। दृढ़ता मान्यपि गृहाणि भूकंपादिभिः पतितानि अवलोक्यन्ते। अपि च दृष्टा उपायाः आत्यन्तिकं परिहारं न ददति। एकः शत्रुः नष्टः अपरः तु आक्रामति। एको व्याधिः चिकित्सितः अपरः पुनः उत्पद्यते। भूकंपातिवृष्ट्यादयः मुहुर्मुहुः जायन्ति। अतः दृष्ट उपायः दुःख निवारण चिंतां न अपगमयति। बुद्धिमन्तो दुःखम् अनिच्छन्तो मार्गान्तरं जिज्ञासन्ते। तत्र कश्चित् आह स्वर्गो नाम कश्चित् अस्ति तत्र सर्वथा दुःखं नास्ति, तत्र सर्वे सुखिनः। स्वर्गगमन उपायाश्च यज्ञाः वेदेषु कथिताः, तदाचरणेन सुखिनो भविष्याम इति सांख्यशास्त्रं तु तदपि निराकरोति। कथमिति द्रक्ष्यामः। पुनः श्वः वयम् अनुवर्तते। प्रियमित्राणि, सर्वाः वार्ताः सर्वं ज्ञानम् अत्रैव। पुनः वयं श्वः अभिलषामः, श्वः पठामः। नमो नमः। नमः संस्कृते।